एवम् अनन्तरं वक्तव्यं भवति तत्राह न खलु तावद् वेदान्तवाक्यगणः प्रयोगयोग्यः सिद्धार्थबोधकत्वेन प्रयोजनशून्यत्वात् सप्तद्वीपावसुन्दरा इत्यादि वाक्यवत् इति तत्र भाष्यवाक्यं वर्तते तत् टीकायाम् एवं लिखितम् टीकायां कुत्र वर्तते हरये नमः हरये नमः अथ अथ इत्यस्मादारभ्यते चेक् करोमि कुत्र वर्तते इत्येव न ज्ञायते अनन्तरम् अथ केवलकर्मजडानां मतम् अनुवदति तत्र आह इत्यादिना एतदुच्यते कर्मजडाः के कर्मजडाः भवन्ति मीमांसकाः अतः मीमांसकानां मतम् इदानीम् अनुवदति तत्र आह इत्यादिना प्रयोगयोग्यः इत्यस्य अर्थः कः उपदेशार्हः इत्यर्थः तदेव उच्यते इदानीं न खलु तावद् वेदान्तवाक्यगणः प्रयोगयोग्यः सिद्धार्थबोधकत्वेन प्रयोजनशून्यत्वात् सप्तद्वीपा वसुन्धरा इत्यादि वाक्यवत् तत्र मीमांसकानाम् अयम् अभिप्रायो वर्तते वेदान्तवाक्यगणः अर्थात् वेदान्तवाक्यसमूहः वर्तते अयं वेदान्तवाक्यसमूहः प्रयोगयोग्यो न भवति अर्थात् उपदेशार्हता तत्र नास्ति गणे उपदेशार्हता एव नास्ति वाक्यं वयम् उपदिशामः कीदृशं वाक्यम् उपदिशामः इति चेत् येन वाक्येन यस्य वाक्यस्य श्रवणेन अन्येषां प्रयोजनं भवति तादृशं वाक्यं वक्तव्यं भवति प्रयोजनशून्यवाक्यस्य प्रयोगेन को वा लाभः प्रयोजनं विना न मन्दोऽपि प्रवर्तते प्रवृत्तिरेव न सिद्ध्यते प्रयोजनं विना प्रवृत्तिमेव न कुर्वन्ति अतः सर्वं वाक्यं कुतः वर्तते सर्वं वाक्यं प्रवृत्तिकर्तृकं भवति अर्थात् प्रवृत्तिं प्रति उपयुक्तं भवति सर्वमपि वाक्यम् एवञ्च यस्य वाक्यस्य श्रवणेन अस्माकं प्रवृत्तिरेव न जायते तेन वाक्येन किं प्रयोजनम् इति तेषां प्रश्नः अतः ते वदन्ति वेदान्तवाक्यानि यानि उल्लसन्ति उपलभ्यन्ते अस्माभिः आद्रियन्ते तानि वाक्यानि ब्रह्माख्यं वस्तु बोधयन्ति तानि वाक्यानि ब्रह्माख्यं वस्तु बोधयन्ति एवञ्च ब्रह्म च सिद्धं वस्तु एवञ्च सिद्धार्थबोधकत्वं वाक्यस्य समागतम् एवञ्च सिद्धार्थस्य बोधनेन अस्माकं किं प्रयोजनं भवति अतः प्रयोजनं नोपलभ्यते इदानीं मत्पुरतः पुस्तकं वर्तते अत्र पुस्तकं वर्तते भवतापि बहुवारम् एतत् पुस्तकं दृष्टम् मत्पुरतः पुस्तकं वर्तते इति एतत् प्रत्यक्षप्रमाणेन भवतामपि सिद्धम् अस्ति एवञ्च सिद्धस्य एतस्य पुस्तकस्य परिचयेन किं प्रयोजनं मया उच्यते एतत् पुस्तकम् एतत् पुनः वेदान्तसूत्रपुस्तकं भाष्यपुस्तकं वर्तते इति अहं वदामि अनेन किं भोः इति प्रश्नः भवति अतः सिद्धार्थस्य बोधनेन प्रयोजनं न सिद्ध्यति तदेव उच्यते प्रयोगयोग्यः न कुतः सिद्धार्थबोधकत्वेन प्रयोजनशून्यत्वात् प्रयोजनं किमपि न सिद्ध्यति यथा सप्तद्वीपावसुन्दरा इति वाक्यप्रयोगेन किमपि प्रयोजनं भवति वा श्रवणेन न भवति तद्वदिव अत्रापि सिद्धार्थस्य ब्रह्मणः बोधनेन एतेषां वाक्यानां प्रयोजनशून्यत्वेन अप्रयोजकत्वम् अनर्थक्यम् इत्यस्मिन्
एतेषां तात्पर्यं वर्तते तदुच्यते। इदानीं तस्य टीकायां पूर्णरूपेण विवृत्तिः प्रदत्ता। तच्च प्रयोजनम् इदानीम् उच्यते। ज्योतिष्टोमादि प्रवृत्ति साध्य स्वर्ग आदि इष्टप्राप्तिरूपम् सुरापानादि निवृत्ति साध्य अनिष्टपरिहाररूपञ्च इत्यर्थः। अर्थात् प्रयोजनं द्विविधं भवति, इष्टप्राप्तिः अनिष्टनिवृत्तिः इति। वाक्यस्य श्रवणानन्तरम् इष्टस्य प्राप्तिर्भवेत् अथवा अनिष्टात् अस्माकं निवृत्तिर्भवेत्। एवञ्च एतादृशम् उभयमपि प्रयोजनं ब्रह्मणः प्रतिपादनेन अस्माकं न सिद्ध्यति इति तेषां मतं। तत्र उच्यते ज्योतिष्टोमयोगः वर्तते। ज्योतिष्टोमेन स्वर्गकामो यजेत इति मीमांसा तत्र पूर्वमीमांसायाम् एतदुच्यते। ज्योतिष्टोमेन स्वर्गकामो यजेत इति वर्तते। स्वर्गेच्छुः स्वर्गकामः ज्योतिष्टोमयागेन स्वर्गं भावयेत् इति वाक्यार्थः। एवञ्च ज्योतिष्टोमयागस्य स्वर्गप्रयोजनत्वं सिद्धम्। एवञ्च ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्यश्रवणानन्तरं यागे अस्माकं प्रवृत्तिर्भवति। एवञ्च प्रवृत्त्या किं प्रयोजनं? स्वर्गरूपफलप्राप्तिरेव प्रयोजनम्। एवञ्च ज्योतिष्टोमादि प्रवृत्तिसाध्य स्वर्गादि इष्टप्राप्तिरूपं प्रयोजनम् एकं प्रयोजनम्। अर्थात् इष्टप्राप्तिरूपम् एकं प्रयोजनं। तदिष्टं किं? स्वर्गादि इष्टं। तत्प्राप्तिरूपं प्रयोजनम् उपलभ्यते। किं साध्यं तत्र? मीमांसकमते साध्यं साधनम् इति कर्तव्यता इति वर्तते। तत्र साध्यं नाम यथा तर्कशास्त्रे साध्यम् इत्युच्यते, साधयितुं योग्यं साध्यम् इति यथा वर्तते तथा न। अत्र साध्यं नाम फलम् इत्यर्थः मीमांसकमते। एवञ्च प्रवृत्तिसाध्यं किं? प्रवृत्तिप्रयोजनं किम् इति चेत् प्रवृत्तिसाध्यं स्वर्गः इति उच्यते। एवञ्च स्वर्गादि इष्टं प्रवृत्तिसाध्यम्। एवञ्च ज्योतिष्टोमेन स्वर्गकामो यजेत इति वाक्यश्रवणानन्तरं स्वर्गेच्छुः पुरुषः स्वर्गेच्छुः तत्र प्रवृत्तिं करोति। एवञ्च प्रवृत्त्या च स्वर्गरूपं फलम् उपलभ्यते। एवञ्च वाक्यस्य प्रवृत्तिकरणे सार्थक्यं भवति। अतः वाक्यस्य सार्थक्यं सिद्ध्यति इति एतेषाम्। अथवा सुरापानादि निवृत्ति साध्य अनिष्टपरिहाररूपञ्च इत्यर्थः। न सुरां पिबेत् इति निषेधवाक्यं भवति। यथा विधिवाक्यं भवति तद्वदेव निषेधवाक्यमपि भवेत्। न कलञ्जं भक्षयेत इति वाक्यं वर्तते। तद्वदेव न सुरां पिबेत् इति वाक्यं वर्तते। एतद् निषेधवाक्यम् इत्युच्यते। एवञ्च अत्र किमुच्यते? सुरापानादि निवृत्तिसाध्यं। सुरापानात् निवृत्तिः अनेन वाक्येन बोध्यते। एवञ्च निवृत्तेः फलं किं? निवृत्तिसाध्यं किम् इति चेत् अनिष्टस्य अनिष्टपरिहाररूपम्। एवञ्च अनिष्टं निवृत्तं भवति। अतः न सुरां पिबेत् इति वाक्यम् अनिष्टपरिहाररूपं प्रयोजनं बोधयति। तदर्थं सुरापानात् निवृत्तिं बोधयति इति रूपेण तस्य वाक्यस्य सार्थक्यं सिद्ध्यति। तदेव उच्यते। अनिष्टं नाम किम्? तत्र अनिष्टं नाम प्रत्यवायः। प्रत्यवायः इत्यस्य अर्थः पापम् इत्यपि भवति। एवञ्च ब्रह्म इति वर्तते। अत्र किं? ब्रह्मणः प्रतिपादनेन ब्रह्म परिनिष्पन्नं सिद्धं वस्तु न तु कर्मवत् साध्यम् तदेव उच्यते।
ब्रह्म इदानीं पूर्वमेव सिद्धं वर्तते। ब्रह्म नित्यं वस्तु भवति, अतः ब्रह्म सिद्धं वस्तु भवति। एवञ्च सिद्धस्य ब्रह्मणः प्रतिपादनेन उपनिषद्वाक्यानां कथं वा सार्थक्यम् इति प्रश्नः। न तु कर्मवत् साध्यम्। कर्म यद्यद्वर्तते तत् साध्यं भवति, परन्तु अतः कर्मणां ज्योतिष्टोमा यागादीनां कर्मणां निरूपणेन तत्र प्रयोजनम् उपलभ्यते। सिद्धवस्तुनः बोधनेन कथं वा अस्माकं प्रयोजनं भवति। अतः प्रयोगार्हत्वं नास्ति, प्रयोगयोग्यत्वमेव तेषां वाक्यानां न भवति इति तेषां वादः। तदेव उच्यते तच्छून्यत्वात् इति। तच्छून्यत्वात् इत्यस्य अर्थः कः? प्रयोजनशून्यत्वात् इत्यर्थः। एवञ्च प्रयोजनशून्यत्वात् प्रयोगार्हत्वं न। एवञ्च वेदान्तवाक्यानि न प्रयोगार्हाणि प्रयोजनशून्यत्वात् इत्यनुमानं पर्यवस्यते अस्माकम्। एवञ्च यदि कश्चित् विद्वान् यदि तं वेदान्तवाक्यगणं प्रयोक्तुम् इच्छुः भवेत् तर्हि ज्योतिष्टोमादि विधिवाक्यैकवाक्यतया तं तद्वाक्यानां प्रयुञ्जानः सन् तस्यापि तद्गणस्य तद्वत्त्वं ब्रूयात् इत्यर्थः। एतदुच्यते। अतः अत्र भाष्ये एवमुच्यते, प्रवृत्तिनिवृत्तिरूप साध्यार्थबोधकानि वाक्यानि सप्तद्वीपा वसुन्धरा इति वाक्यं वर्तते। इयम् अस्यां वसुन्धरायां सप्तद्वीपानि सन्ति, द्वीपाः भवन्ति इति उच्यते। परन्तु अनेन किमपि प्रयोजनं नोपलभ्यते, सिद्धस्य वस्तुनः बोधः भवति तावदेव इति तद्वाक्यस्य प्रयोजनशून्यत्वं यथा वर्तते तथैव अत्रापि इति तत् दृष्टान्तवाक्यं भवति। अर्थलिप्सुः नृपं गच्छेत्, मन्दाग्निः न जलं पिबेत् इति लोके, स्वर्गकामो यजेत, सुरां न पिबेत इति वेदे च इति। लौकिकवाक्यं नोक्तं तत्र, केवलं वेदवाक्यं स्वीकृत्य तत्र समन्वयः कृतः। इदानीम् अत्र लौकिकवाक्यमपि उच्यते। लोके एवं प्रयोगः भवति। अर्थलिप्सुः नृपं गच्छेत् इति वर्तते। यस्य अर्थविषयक इच्छा वर्तते सः नृपं गच्छेत् इति वर्तते। एवञ्च अस्य वाक्यस्य प्रयोजनवत्वं वर्तते। एवञ्च अर्थलाभः प्रयोजनं भवति। नृपं प्रति गमनेन अस्माकम् अर्थलाभः भवति। एवञ्च अर्थस्य लाभः एव प्रयोजनं। तदर्थं गच्छेत् इति उच्यते विधिवाक्यम्। एवञ्च अत्र प्रवृत्तिसाध्यत्वं वर्तते। एवमेव मन्दाग्निः न जलं पिबेत् इति वर्तते। यस्य अग्निः जठराग्निः मन्दीभूतः सः जलं न पिबेत्, पुनः तदुपरि जलस्य पानं न भवेत् इति निषेधवाक्यम् एतत्। अनेन निषेधवाक्येन निवृत्तिरूपं जलपाननिवृत्तिरूपं प्रयोजनं सिद्ध्यति। एवञ्च प्रवृत्तिरूपं निवृत्तिरूपम्। एवञ्च एतादृशवाक्यानां सार्थक्यं लोकेऽपि सिद्धं। तद्वदेव स्वर्गकामो यजेत न सुरां पिबेत् अथवा न सुरां न पिबेत इत्यादि वेदे च न हि प्रयोजनमनुद्दिश्य वाक्यप्रयोगः सम्भवति। तदेव उक्तम्। प्रयोजनाभावे वाक्यप्रयोगेन किं वा प्रयोजनं भवति। अतः प्रयोजनमनुद्दिश्य वाक्यप्रयोगः न सम्भवति। एवञ्च उपनिषद्वाक्यानि यानि सन्ति तानि सिद्धार्थस्य ब्रह्मणः प्रतिपादनेन प्रयोजनशून्यानि वर्तन्ते। अतः प्रयोजनयोग्यत्वमेव तेषां वाक्यानां नास्ति इति तेषां वादः। तच्च प्रवृत्तिनिवृत्तिसाध्य इष्ट आप्ति अनिष्ट परिहारात्मकम् अवगतम्। तदेव उच्यते। वाक्यप्रयोगः प्रयोजनमनुद्दिश्य न सम्भवति। प्रयोजनं कीदृशं भवति इति चेत् प्रवृत्तिनिवृत्तिसाध्य इष्टप्राप्ति अनिष्ट परिहारात्मकम्। इष्टप्राप्तिरूपं भवति प्रवृत्ति। साध्यं किम्?
प्रवृत्तिं प्रति किं प्रयोजनं प्रवृत्तिसाध्यं किम् इष्टप्राप्तिः निवृत्तिसाध्यं किम् अनिष्टनिवृत्तिः अनिष्टपरिहारः एवञ्च एतादृशरूपं प्रयोजनम् अवश्यम् अस्माकम् उपलभ्येत यदि वाक्यश्रवणानन्तरं प्रवृत्तिः एव न भवति एवञ्च इष्टप्राप्तिः कथम् उपलभ्यते निवृत्तिः एव न भवति एवञ्च अनिष्टपरिहारोऽपि कथं भवेत् अतः प्रयोजनम् आवश्यकम् एतादृशं प्रयोजनं सिद्धवाक्यप्रयोगेन न सिद्ध्यति तदेव उच्यते ब्रह्म खलु परिनिष्पन्नं वस्तु ब्रह्म इति यद्वर्तते तत्पुनः परिनिष्पन्नं वस्तु परिनिष्पन्नं नाम किं सिद्धं वस्तु अतः पूर्वमेव एतस्य वाक्यस्य प्रयोगानन्तरम् एव तत् न सिद्ध्यते तत्पूर्वमपि अनादिकालतः ब्रह्म सिद्धं वर्तते अतः परिनिष्पन्नं वस्तु सिद्धं वस्तु तद्बोधकस्य सत्यं ज्ञानमनन्तं ब्रह्म इति तैत्तरीय भाष्ये तैत्तरीय श्रुतौ एतत् वाक्यं श्रूयते सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमे व्योमन् इत्यादि वाक्यानि उपलभ्यन्ते एवञ्च ब्रह्मणः स्वरूपम् उच्यते ब्रह्म कीदृशं ब्रह्म सत्यस्वरूपं ज्ञानस्वरूपम् अनन्तस्वरूपम् इत्युच्यते एवञ्च सिद्धस्य वाक्यस्य कथनेन प्रयोजनं नास्ति इति इत्यादि वाक्यस्य तच्छून्यत्वात् अर्थात् प्रयोजनशून्यत्वात् न तत् योग्यत्वम् अतः प्रयोगयोग्यत्वं नास्ति उपदेशार्हत्वम् एतेषां वाक्यानां न भवति इत्युच्यते यदि कश्चित् तं प्रयुक्षुः भवेत् तर्हि प्रयोजनवत् वाक्यैकवाक्यतया तं प्रयुञ्जानः तस्यापि तद्वत्त्वं ब्रूयात् यदि कश्चित् तं प्रयुक्षुः भवेत् प्रयोक्तुं कस्यचित् पुरुषस्य इच्छा कदापि भवेद्वा भवति मीमांसकमतेऽपि एतादृशानि वाक्यानि बहूनि अस्माकम् उपलभ्यन्ते इत्युच्यते तानि वाक्यानि अर्थवादवाक्यानि इत्युच्यन्ते तत्र तत् वाक्यं विधिवाक्यं न भवति एवञ्च विधिवाक्यभिन्नानि वाक्यानि तत्रापि उपलभ्यन्ते तेषां वाक्यानां का गतिः इति प्रश्नः तत्र अवतरति अतः तत्र तस्य प्रश्नस्य उत्तरं किं दीयते तत्र प्रयोजनवद् वाक्यैकवाक्यत्वं वर्तते अर्थात् प्रयोजनबोधकं यद्वाक्यं वर्तते तेन वाक्येन एकतात्पर्यवत्वम् इत्यर्थः वाक्यैकवाक्यत्वं नाम किम् एकतात्पर्यवत्वम् अर्थात् विधिवाक्यस्य यत् प्रयोजनं भवति तदेव प्रयोजनं विधिभिन्नवाक्यस्यापि भवति कथं तद्वाक्यस्य भवति एतत् सर्वम् अत्र स्फुटीकृतं वर्तते उत्तरत्र तत्पुनः ब्रूमः वयम् अतः वेदान्तवाक्यानामपि प्रयोजनद्वाक्यवाक्यत्वं प्रयोजनं किञ्चित् वाक्यम् उच्यते प्रयोजनवद्वाक्यं भवति किञ्चित् तद्वाक्येन तात्पर्यवत्वं सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यानामपि तद्वाक्येन एकतात्पर्यवत्वं वर्तते अतः तत्र मीमांसकमते तत्र यथा वाक्यैकवाक्यतया अर्थात् एकतात्पर्यवत्वेन प्रयोजनभिन्नवाक्यानामपि प्रयोगार्हत्वं सिद्ध्यति तद्वदेव अत्रापि वेदान्ते सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि सिद्धवस्तुबोधकं यद्वाक्यं वर्तते तस्यापि वाक्यस्य वाक्यैकवाक्यतया एकतात्पर्यवत्वेन विधिवाक्यानां यथा प्रयोजनत्वं पूर्वमेव सिद्धं तेन वाक्येन एतेषां सिद्धवस्तुबोधकवाक्यानामपि वाक्यैकवाक्यत्वं स्वीकृत्य अस्माभिः एकवाक्यत्वम् आगतम् अतः सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यानामपि प्रयोजनवत्वं सिद्ध्यति यथा
अर्थवादवाक्यानां प्रयोजनवत्वं कल्प्यते तद्वदिव इति अत्र उच्यते। अतः तदेव उक्तं तस्मात् प्रयुक्तिर्भवेत् तर्हि प्रयोजनवत् वाक्यैकवाक्यतया तयं प्रयुञ्जानः तस्यापि तद्वत्वं ब्रूयात्। अतः प्रयोजनशून्यस्यापि वाक्यस्य प्रयोजनवत्वं तत्र भूयात्। तस्मात् कर्तृदेवता कर्तृप्रतिपादनेन तद्वान् तद्वाक्यगणः तद्योग्यो भवति इति। अतः एतदुच्यते कर्तृदेवता कर्तृप्रतिपादनेन यागस्य यागो नाम कः तत्र यजेत इति उच्यते। यजेत इत्यत्र यागं कुर्यात् इत्यर्थः। यागो नाम कः इत्यस्य इदमुत्तरं तत्र कुत्र मीमांसायाम् एतदुच्यते। यागस्य द्वे रूपे द्रव्यं देवता च इति। यागस्य द्वे रूपे द्रव्यं देवता च। सर्वत्रापि यागेषु अस्माभिः किम् उपलभ्यते तत्र काष्ठानि एकत्र स्थाने काष्ठानि प्रक्षिपन्ति अनन्तरं तत्र घृतं तत्र निक्षिप्यते अथवा अन्यद् हविद्रव्यं तत्र निक्षिप्यते। तेन किं भवति तत्र धूमः सर्वत्र आवृणोति। एतावदेव सर्वेष्वपि यागेषु एतत् समानं भवति। एवञ्च यागे भेदः कथं भवति? अयं यागः ज्योतिष्टोमयागः अयम् अश्वमेधयागः इत्यादिकं कथं ज्ञायते इति चेत् तत्र उक्तं यागस्य द्वे रूपे द्रव्यं देवता च। यदा द्रव्यं भिन्नं भवति देवतायाः भेदः यत्र भवति तेन च भेदेन अस्माभिः यागोऽपि भिद्यते। अतः अयं यागः अश्वमेधयागः अयं कारीरीयागः अयं ज्योतिष्टोमयागः इत्यादि यागानां भेदे कारणं किम् इति चेत् द्रव्यस्य देवतानां च भेदात् इति उच्यते। एवञ्च एतदेव उच्यते। एवञ्च देवता यागेषु देवतायाः अपि प्राधान्यं भवति। एवञ्च देवताबोधकत्वेन देवतायाः विशिष्टरूपत्वप्रतिपादनेन सिद्धवाक्यानामपि सार्थक्यं वक्तुं शक्यते। इदानीं कस्यचित् यागस्य इदानीं ब्रह्मदेवः देवता कः तत्र ब्रह्म तदानीं सत्यं ज्ञानमनन्तं ब्रह्म इति ब्रह्मणः वैशिष्ट्यं तत्र उक्तम्। एवञ्च यागस्य या देवता वर्तते तद्विषयक तत्कर्तृप्रतिपादनेन देवताख्यकर्तृप्रतिपादनेन तद्वाक्यमपि प्रयोजनवत्वं तद्वाक्यं प्रयोजनवत् भवति इति प्रतिपादयितुं शक्यते। तदेव च तस्मात् कर्तृदेवता कर्तृप्रतिपादनेन तद्वान् वाक्यगणः तद्वाक्यगणः तद्योग्यो भवति। अर्थात् प्रयोगयोग्यो भवति उपदेशार्हः भवति इति वक्तुं शक्यते। आहत एवं जैमिनिः एतत् सर्वं पूर्वपक्षिभिः एवमुच्यते। एतत् सर्वं नास्माभिः उक्तम् आहत जैमिनिः जैमिनिरेव एवम् उवाच। किमुवाच? आम्नायस्य क्रियार्थत्वाद् अनर्थक्यम् अतदर्थानां तस्माद् अनित्यत्वम् उच्यते इति जैमिनिसूत्रमेव वर्तते। आम्नायस्य क्रियार्थत्वात् सर्वोऽपि आम्नायः सर्वोऽपि वेदः क्रियार्थः अर्थात् क्रियां बोधयति। अर्थात् कार्ये कार्यान्विते वा शक्तिः तत्र वक्तव्यं भवति। क्रियार्थत्वात् क्रियाप्रयोजनवत्वात् अन्य क्रियार्थत्वात् अतदर्थानां यदि विधिबोधकत्वं वाक्यानां यदि न भवति
तर्हि आनर्थक्यम् इति तस्माद् अनित्यत्वम् उच्यते। तस्मात् उपदेश अनर्हत्वं तेषां वाक्यानाम् इति तैः तत्र प्रतिपादितं वर्तते। एवञ्च तदेव उच्यते इति सूत्रमेव वर्तते। अनन्तरं तद्भूतानां क्रियार्थेन समाम्नायः अर्थस्य तन्निमित्तत्वादित्यपि जैमिनिसूत्रं वर्तते इति ये पूर्वपक्षस्य अयं सारः। एवञ्च उत्तरत्र तस्य खण्डनं क्रियते मयैवं भ्रमितव्यम् इति उत्तरत्र तस्य खण्डनं पुनः क्रियते। इदानीं तदुच्यते पुनः। तत्र टीकायां किमुक्तम् इति वयम् आलोकयामः। तत्र टीकायाम् उक्तं यदि कश्चित् विद्वान् यदि तं वेदान्तवाक्यगणं प्रयोक्तुम् इच्छुर्भवेत् तर्हि ज्योतिष्ठोमादिविधिवाक्यैकवाक्यतया तं तद्वाक्यगणं प्रयुञ्जानः सन् तस्यापि तद्गणस्य तद्वत्वं ब्रूयात् इत्यादिकं तत्र उक्तं। तस्य अर्थः अत्र स्फुटीकृतः। तथा तस्य तद्वत्वं स्वयं दर्शयति। कथं तद्वत्वं भवति? अर्थात् प्रयोजनवत्वं सिद्धवस्तुबोधकवाक्यस्यापि प्रयोजनवत्वं कथं वा वक्तव्यम् इति चेत् तद्दर्शयति। क्रतु इति यज्ञादिभूताया देवता विष्णुवादयः ये च यज्ञकर्तारः यजमानाः तत्प्रतिपादनेन। एवञ्च उभयस्य प्रतिपादनं कर्तुं शक्यते। कदाचित् देवतां प्रतिपादयितुं देवतायाः प्रतिपादनेन सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यानां सार्थक्यम्, अथवा यागस्य यः कर्ता यजमानः वर्तते तत्प्रतिपादनद्वारेण सिद्धवाक्यस्यापि प्रयोजनवत्वं वक्तुं शक्यते इति उच्यते। तदेव उच्यते यज्ञकर्तारः यजमानाः तत्प्रतिपादनेन तद्वाक्यगणः इत्यस्य सिद्धार्थबोधकवाक्यगणः प्रयोजनवान् सन् प्रयोगयोग्यो भवति इति भाष्यवाक्यस्य तात्पर्यम्। इदानीम् उच्यते विधिवाक्यानां यत् फलवत्वं तदेव वेदान्तवाक्यानाम् इति निष्कर्षः। अर्थात् विधिवाक्य एवञ्च सिद्धार्थबोधक वेदान्तवाक्यस्य कथं सार्थक्यम् इति चेत् विधिवाक्येन एकतात्पर्यवत्वं सिद्धार्थबोधकवाक्यस्यापि वर्तते। एवञ्च विधिवाक्यानां यत् फलवत्वं भवति तदेव वेदान्तवाक्यानाम् इति निष्कर्षो भवति। अर्थात् वेदान्तवाक्यानामपि विधिवाक्यस्य यत् फलं भवति तदेव फलं सिद्धार्थबोधकवाक्यस्यापि वर्तते इति कृत्वा सिद्धार्थबोधकवाक्यस्य सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यस्य प्रयोजनवत्वं सिद्ध्यति। अतः आनर्थक्यं नास्ति इत्यर्थः। स्वाभ्युपगमे जैमिनिसम्मतिं दर्शयति। आह च एवं जैमिनिः इति अत्र पूर्वपक्षिभिः यदुक्तं तस्मिन् विषये प्रमाणं दर्शयति। आम्नायस्य तदर्थत्वात् आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम् इति तत्र सूत्रं वर्तते। आम्नायस्य इति पूर्वपक्षसूत्रं। तत्र तस्य अर्थः कः इत्येतत् आम्नायस्य सर्वस्यापि वेदस्य क्रियार्थत्वात् कर्मपरत्वं कार्ये कार्यान्विते वा शक्तिः इति वक्तव्यम्। अर्थात् कर्मपरत्वं वक्तव्यम्। अतदर्थानां क्रियापरता रहितानां क्रियाबोधकत्वं यस्य वाक्यस्य नास्ति तादृशवाक्यानां तदुक्तं सोरोदीत् इत्यादि वाक्यानां सोरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् इति वर्तते। एकं तत्र मीमांसा मध्ये एतद्वाक्यम् उदाहरणत्वेन तल्लिखितम्। सोरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् इति वर्तते। सः अरोदीत् रुद्रः अरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् इति वाक्यं वर्तते। तस्य अर्थं किम्? अर्थः कः विचारयामः।
एवञ्च सूरोदोत् इत्यादि वाक्यानाम् तस्य एतेषां वाक्यानां किं तत्र प्रयोजनवत्वं कथं विधिवाक्येन एकवाक्यत्वं वर्तते अर्थवादवाक्यानाम् अतः तस्य प्रयोजनत्वं सिद्ध्यति यथा तद्वत् इति अर्थः अतदर्थानं क्रियापरत्वं नास्ति अतः अनर्थक्यम् इति सोरोदित् इति उच्यते अनर्थक्यं धर्मप्रमिति रूप अर्थप्रतिपादकत्व विरहः इत्यर्थः अनर्थक्यं नाम किम् इच्छेत् धर्मप्रमिति रूप अर्थप्रतिपादकत्व विरहः धर्म प्रमितिः नाम प्रमा ज्ञानम् इत्यर्थः धर्मज्ञानरूप अर्थप्रतिपादकत्व विरहः धर्मप्रतिपादकत्वं नास्ति इत्यर्थः धर्मप्रतिपादकत्वं नास्ति इति मीमांसकमतमनुसृत्य एतदुच्यते यतः धर्मो नाम पुण्यम् इति अत्र नार्थः एवञ्च वेदान्तवाक्यानां धर्मप्रतिपादकपरत्वं वर्तते एव परन्तु मीमांसकमतमनुसृत्य धर्मो नाम कः धर्मो नाम कः तत्र मीमांसकमते तदेव उच्यते ओम् अथातो धर्मजिज्ञासा ओम् इति प्रथमं सूत्रं को नाम धर्मः इत्येत् वेदप्रतिपाद्यप्रयोजनवदर्थो धर्मः इति धर्मस्य लक्षणं तत्र उक्तं वर्तते वेदप्रतिपाद्यत्वे सति प्रयोजनवत्वे सति अर्थवत्वं धर्मस्य लक्षणम् इति उक्तम् एवञ्च यागादिरेव धर्मः यतः यागस्य वेदप्रतिपाद्यत्वं वर्तते प्रयोजनवत्वमपि स्वर्गादिप्रयोजनमपि तस्य वर्तते एवञ्च वेदप्रतिपाद्यत्वं वर्तते प्रयोजनवत्वं वर्तते अर्थपरत्वं वर्तते प्रयोजनपरत्वं वर्तते सुखप्राप्तिर्भवति एवञ्च वेदप्रतिपाद्यत्वे सति प्रयोजनवत्वे सति अर्थवत्वं धर्मस्य लक्षणं यागादिरेव धर्मः इति तत्र उच्यते तदु अत्र तत्स्वीकृत्य उच्यते इदानीं धर्मप्रभृति रूप अर्थप्रतिपादकत्व विरहः इत्यस्य यागादि धर्मप्रमिति रूप अर्थप्रतिपादकत्वं नास्ति इत्यर्थः अनर्थक्यं नाम तदेव उच्यते सिद्धान्तमाह तद्भूता इति तदुच्यते तत्र भाष्यवाक्यं तया तं प्रयुञ्जानः तस्यापि तत्त्वं तस्मात् क्रतुदेवता कर्तृप्रतिपादनेन तद्वान् वेदवाक्यगणः तद्योग्यो भवति अतः जैमिनिः आम्नायस्य क्रियार्थत्वात् अनर्थक्यम् अतदर्थानाम् इति तस्मात् अनित्यत्वम् उच्यते इति जैमिनिसूत्रम् उक्तम् तत्र तस्य वाक्यस्य कः अर्थः इत्यपि अस्माभिः तत्प्रतिपादितम् एवञ्च आम्नायस्य क्रियार्थत्वात् अनर्थक्यम् अतदर्थानाम् अस्य अर्थस्य वाक्यस्य अर्थः कः सर्वस्यापि वेदस्य अनुष्ठानबोधकत्वं भवति क्रियाबोधकत्वम् अङ्गीकरणीयम् यदि क्रियाबोधकत्वं वेदवाक्यस्य न अङ्गीक्रियते अथवा धर्म तदेव क्रियापरकत्वं यदि न अङ्गीक्रियते तदेव क्रियाबोधकत्वम् अथवा क्रियापरत्वं यदि न भवति तर्हि तादृश अर्थप्रतिपादकत्वं न भवति तर्हि अनर्थक्यम् इत्यस्य यद्यपि अप्रामाणिकत्वम् इत्यर्थः प्रायः तस्य अतः अक्रियापरकं यद्वाक्यं वर्तते तस्य अनित्यत्वम् अनित्यत्वम् इत्यस्य अर्थः कः एवञ्च अनित्यत्वं नाम अफलत्वम् इत्यर्थः अनित्यत्वं नाम निष्फलत्वम् इत्यर्थः अतः क्रियापरत्वं वाक्यानाम् आवश्यकम् एवञ्च क्रियापरकं यद्वाक्यं वर्तते तेन वाक्येन सह एकवाक्यत्वम् एकतात्पर्यवत्वं वा अन्येषां वाक्यानां बोधनीयम् इति तद्भूतानां क्रियार्थेन तत्त्वात् इत्यपि उक्तम् अतः ततु इदानीं तस्य सर्वस्यापि इदानीं खण्डनम् अत्र क्रियते तत् किमुच्यते अत्र
आम्ना तद्भूतानां क्रियार्थेन समाम्नायः अर्थस्य तन्निमित्तत्वात् इति तदेव उक्तं तद्भूतानां क्रियार्थेन समाम्नायः अर्थस्य तन्निमित्तत्वात् इति इत्यपि जैमिनीयसूत्रम् एव भवति एवञ्च अस्यापि अयमेव अभिप्रायो वर्तते अतः क्रियापरत्वं क्रियाबोधकत्वं यदि नाङ्गीक्रियते तर्हि व्यर्थत्वम् इत्यत्र तात्पर्यम् अतः मयैवं भ्रमितव्यम् एवं भ्रमा मास्तु इत्युच्यते अतः मध्वाचार्यैः किं क्रियते अथातो धर्मज एवञ्च मीमांसकमतस्य अभिप्रायः कः सिद्धार्थबोधकत्वं नाङ्गीकरणीयम् इत्यर्थः अतः मध्वाचार्यैः एवमुच्यते अथातो ब्रह्मजिज्ञासा ओम् अथ अधिकारप्राप्त्यनन्तरम् अतः अतः इत्यस्य बहवः अर्थाः सम्भवन्ति अतः मोक्षाख्यप्रयोजनतद्भावात् इति एकः अर्थः द्वितीयः अर्थः अतः सिद्धे व्युत्पत्तिसद्भावात् इत्यर्थः सिद्धे अर्थे अपि वाक्यानां तात्पर्यं वर्तते न वर्तते इति मीमांसकानां मतम् अस्माकं वेदान्तिनां मतं किम् इत्युक्ते सिद्धे व्युत्पत्तिसद्भावात् सिद्धार्थबोधकत्वं यद्यङ्गीक्रियते तर्हि अपि प्रयोजनवत् शून्यत्वं न सिद्ध्यति इति सिद्धार्थबोधकत्वात् ब्रह्मजिज्ञासा कर्तव्या इति सूत्रार्थः तत्र लिख्यते तदेव उच्यते प्रवृत्तिनिवृत्तिबोधकता विरहेऽपि यद्यपि प्रवृत्तिबोधकत्वं निवृत्तिबोधकत्वं सत्यं ज्ञानमनन्तं ब्रह्म इत्यस्य वाक्यस्य न भवति इति भवद्भिरुच्यते तथापि परमपमूर्तरूप ब्रह्म अस्तित्वबोधनेनैव तस्य तद्वत्वात् तदेव अस्मिन्नेव वाक्येऽपि प्रयोजनं किम् इत्यपि तत्रैव लिखितं किम् अनेन वाक्येन किं बोध्यते ब्रह्म अस्तित्वं बोधयति इदं वाक्यम् कीदृशं ब्रह्मणः कीदृशस्य ब्रह्मणः अस्तित्वं बोधयति परमपुमर्तरूप ब्रह्म अस्तित्वबोधनेनैव ब्रह्म यद्वर्तते ब्रह्म नाम विष्णुः इत्यर्थः ब्रह्मशब्दस्य विष्णावेव इति भाष्ये उच्यते अतः परमपुमर्तत्वरूप ब्रह्म परमपुमर्तत्वम् अस्माकं मते परमपुमर्तत्वं कृष्णः एव कृष्णप्राप्तिरेव मोक्षः मुक्तिर्नाम किं कृष्णस्य प्राप्तिः अर्थात् सायुज्यप्राप्तिः इत्यर्थः एवञ्च ब्रह्म अस्तित्व परमपुमर्तरूप ब्रह्म अस्तित्वबोधनेनैव तस्य तद्वत्वात् प्रयोजनवत्वं सिद्ध्यति इति तत् निधि सत्तावबोधकवाक्यवत् तदेव उच्यते निधिसत्ताबोधकं वाक्यं यद्भवति तत्र निधिः यः निधिः वर्तते तत् तदेव अस्माकं पुमर्तरूपं भवति प्रयोजनरूपं भवति निधिरेव प्रयोजनरूपम् अतः निधिबोधकवाक्यस्य पुनः प्रयोजनान्तरं न मृग्यं तदेव प्रयोजनरूपं भवति तद्वदेव ब्रह्म अस्तित्वं बोधयति सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्यम् एवञ्च ब्रह्म च स्वयं प्रयोजनरूपं भवति ब्रह्म एवञ्च यथा निधिवाक्यस्य निधिवाक्यं भवति निधिः एव प्रयोजनरूपं भवति तद्वदिव अत्रापि ब्रह्म परमपुमर्तरूपं वर्तते तादृशब्रह्म अस्तित्वबोधनेनैव प्रयोजनवत्वम् अस्माकम् उपलब्धम् यथा निधिसत्ताबोधकवाक्यवत् अत्र तद् टीकायां तत्सर्वं विवृतं वर्तते तदेव उच्यते अत्र वर्तते तदुक्तम् अनर्थक्यम् अतदर्थानाम् इति सिद्धान्तं तद्भुत इति तस्य अर्थः क्रियार्थेन वाक्येन तद्भुतानाम् इत्यस्य अर्थः कः तद्भुतानाम् इत्यस्य अक्रियार्थानां समाम्नायः
समुच्चारणं सम्बन्धः अर्थात् क्रियार्थवाक्यं यद्वर्तते तेन साकम् अक्रियार्थानां यदि समुच्चारणं भवति तर्हि अर्थवत्वं प्रयोजनवत्वं तत्र यथा सिद्ध्यते तथैव अतः सिद्धार्थबोधकत्वेनापि आनर्थक्यं न सम्भवति इति तदेव उच्यते कुतः अर्थस्य इति पदार्थस्य वाक्यार्थहेतुत्वात् इत्यर्थः किमपि उच्यते अर्थस्य इति अत्र अस्य कुत्र वर्तते हरे नमः मूले परमूर्ध क्रियार्थेन समाम्नायः अर्थस्य तन्निमित्तत्वात् इति जैमिनिसूत्रं वर्तते तद्भूतानां क्रियार्थेन समाम्नायः अर्थस्य तन्निमित्तत्वात् इति वर्तते अस्य अर्थः लिखितः अर्थस्य तन्निमित्तत्वात् इति वर्तते अर्थस्य पदार्थस्य तन्निमित्तत्वात् इति वाक्यार्थहेतुत्वात् इति लिखितम् अर्थात् अस्य वाक्यस्य अयमर्थः यथा अलङ्कारशास्त्रे एतदुच्यते अलङ्कारशास्त्रे कश्चन श्लोकः तत्र एवमेव वर्तते यथा पदार्थानां बोधनानन्तरं वाक्यार्थज्ञानं जायते एवञ्च वाक्यार्थज्ञानं प्रति पदार्थज्ञानं कारणं भवति एकैकस्य पदस्य कः अर्थः इति ज्ञानानन्तरमेव किल वाक्यार्थबोधः जायते एवञ्च पदार्थानां वाक्यार्थबोधकारणत्वम् अङ्गीक्रियते तथैव इत्यर्थः तदेव उच्यते पदार्थस्य वाक्यार्थहेतुत्वात् अतः पदार्थानां यथा वाक्यार्थहेतुत्वं भवति तद्वदिव अत्रापि क्रियार्थेन वाक्येन अक्रियार्थानाम् अपि समुच्चारणं भवेत् यदि भवति तर्हि तत्पदार्थज्ञानम् इव भवति यथा वाक्यार्थज्ञानं प्रति पदार्थज्ञानं कारणं भवति तद्वदिव तत्र क्रियाबोधकवाक्यानाम् अपि सम्यक् ज्ञानं तदानीमेव जायते यदा अक्रियवाक्यानाम् अर्थज्ञानानन्तरम् एवञ्च अक्रियार्थबोधनेन क्रियायाः प्रयोजनवत्वज्ञानम् अस्माकम् उपलभ्यते इत्यर्थः तदेव पदार्थस्य वाक्यार्थबोधी हेतुत्वादित्यर्थः तदेतन्मतं निरस्यते मयिमित्यादि तस्य तद्वाक्यगणस्य तत् इत्यत्र तत्सत्त्वप्रत्ययात् अर्थात् तादृश ब्रह्म अस्तित्व अवगमात् सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यानां ब्रह्म अस्तित्वं प्रतिपादयन्ति इदं वाक्यम् एवञ्च ब्रह्म अस्तित्व अवगमः भवति अस्माकं ज्ञानम् उपजायते एवञ्च सः पुरुषार्थः प्रकाशते इति न तस्य फलशून्यत्वं यदा ब्रह्म अस्तित्वज्ञानम् अस्माकं जायते तदानीम् अस्माकं मोक्षः उपलभ्यते एव एवञ्च ब्रह्मज्ञानम् आवश्यकं भवति यदि ब्रह्मज्ञानमेव न उपलभ्यते तर्हि मोक्षः कथं भवति मोक्षः अपि ब्रह्मस्वरूपमेव भवति इति एकः पक्षः नैव ब्रह्म अन्यत् मोक्षः इति यद्युच्यते तर्हि तदपि पुनः ब्रह्म अस्तित्वज्ञानेनैव अस्माकम् उपलभ्यते अन्यथा यदि ब्रह्मणः अस्तित्वमेव न ज्ञायते तर्हि ब्रह्मज्ञानेन कथं सिद्ध्यति ब्रह्मज्ञानार्थं ब्रह्म अस्तित्वज्ञानम् आवश्यकं किल अतः तदेव उच्यते अवगमात् सः पुरुषार्थः प्रकाशते न तस्य फलशून्यत्वम् अतः फलशून्यत्वं नास्ति परिनिष्पन्न वस्तु परेष्वपि वाक्येषु फलवत्वं दृष्टम् इदानीम् उच्यते इदानीं दृष्टान्तः अत्र उच्यते इदानीं परिनिष्पन्न वस्तु परेष्वपि वाक्येषु यत् वस्तु पूर्वं सिद्धं वर्तते तादृशसिद्धस्य वस्तुनः प्रतिपादनेन फलं न भवति इति मीमांसकानां मतं परन्तु
सिद्धार्थबोधकत्वेनापि फलं भवति इत्यस्मिन् विषये दृष्टान्तः अस्माभिः प्रतीयते। पुत्रस्ते जातः इति वाक्यं किल, तत्र मूले किमुच्यते इति मैवं ब्रवीतं परममूर्तम् अस्ति तस्य तद्वाक् यथा त्वया त्वद्गृहे निधिरस्ति इति तद्वाक् तत्प्राप्त्येकलक्षणः पुमर्तः तथा अक्षय आनंद चिद्रूपम निरवध्य सर्व सुहृद सुहृदात्मप्रदम मदंशि ब्रह्मा अस्ति इति ज्ञातम्। एतत् ज्ञातुं शक्यते। त्वद्गृहे निधिरस्ति इति वाक्येन किं ब्रवति? तत्प्राप्त्येकलक्षणः पुमर्तः। तादृश निधिप्राप्तिरेव पुमर्तः। एवञ्च तथा अक्षय आनंद चिद्रूपम निरवध्य सर्वसुहृदात्मप्रदम मदंशि ब्रह्म अस्ति इति सिद्धवस्तुनः प्रतिपादनं भवति। सतु तद्ब्रह्म निरवध्यं भवति, सर्व सुहृत् भवति, आत्मप्रदं भवति, मदंशित्वं तत्र वर्तते। एवञ्च अक्षय आनंद चिद्रूपं वर्तते तद्ब्रह्म इति तादृशं ब्रह्म अस्ति इति अस्माकम् अनेन वाक्येन ज्ञानं सिद्ध्यते। एवञ्च तत्सत्त्वप्रत्ययदादेव तत्सत्त्वस्य ज्ञानादेव सः इति न तद्वत्त्वविरहः। अतः तद्वत्त्वज्ञानादेव अस्माकं प्रयोजनरूपत्वं सिद्ध्यति। अतः आनर्थक्यं नास्ति, प्रयोजनशून्यत्वं न भवति इति। लोके इदानीं कः दृष्टान्तः इति प्रश्ने इदानीम् उच्यते। कमपि पुरुषं स्वीकृत्य तं प्रति पुत्रस्ते जातः इति उच्यते। पुत्रस्ते जातः इति वाक्यस्य श्रवणेन कस्यचित् ब्राह्मणस्य तावत्पर्यन्तं कन्यकाः तस्य समुत्पन्नाः। इदानीं कश्चन पुत्रः समुत्पन्नः, ब्राह्मणमुद्दिश्य पुत्रस्ते जातः इति उक्तम्। ते पुत्रः कश्चन जातः इति वाक्यश्रवणानन्तरम् आनन्दः भवति वा न वा? तस्य अत्यधिक आनन्दः भवत्येव। एवञ्च आनन्दः एव प्रयोजनम्। तादृशप्रयोजनप्राप्तिः पुत्रस्ते जातः, यद्यपि सः पुत्रः समुत्पन्नः वर्तते, सिद्धो वर्तते पुत्रः। एवञ्च सिद्धस्य पुत्रस्य प्रतिपादकत्वं वर्तते पुत्रस्ते जातः इति इत्यनेन सिद्धस्य वस्तुनः प्रतिपादनं भवति तावदेव। अत्र तत्र पितरम् उद्दिश्य एतत् करणीयम् एतन्न करणीयम् इति इष्टप्राप्ति प्रवृत्तिं वा निवृत्तिं वा एतद्वाक्यं न बोधयति। अथापि किं भवति? प्रवृत्तिनिवृत्तिं न बोधयति। अथापि एतद्वाक्याश्रवणानन्तरम् आनन्दरूपं प्रयोजनं सः प्राप्नोति वा न प्राप्नोति? प्राप्नोत्येव। एवञ्च सिद्धार्थबोधकं यद्वाक्यं भवति तस्य प्रयोजनशून्यत्वं न वक्तव्यम् इत्यत्र इदम् उदाहरणं भवति। अपि च नायं सर्पः रज्जुरेव इत्यादि उक्तं। तत्र उच्यते स्वरूपपरेष्वपि वाक्येषु हर्ष भयनिवृत्तिरूपबलवत्वं दृष्टम्। तत्र आनन्दरूपप्रयोजनवत्वं सिद्धम्। अनन्तरं वाक्यं नायं सर्पः इयं रज्जुरेव इति उच्यते। नायं तत्र रज्जुं दृष्ट्वा अयं सर्पः इति यस्य भ्रान्तिः सञ्जाता तं पुरुषमुद्दिश्य नायं सर्पः इयं रज्जुरेव इति वाक्यं वयं ब्रूमः। तदानीं किमपि फलं तस्य सिद्ध्यति वा न वा? प्रयोजनं भवति वा न वा? भवति। किं भवति? नायं रज्जुः इति इयं नायं सर्पः इयं रज्जुरेव
इति वाक्यश्रवणानन्तरं पूर्वं भ्रान्त्या तत्र रज्जुं दृष्ट्वा अयं सर्पः इति भ्रान्तिः समुत्पन्ना अनया भ्रान्त्या तच्छरीरे भयमाविष्टमासीत् इदानीं नायं सर्पः इयं रज्जुरेव इत्यादि वाक्यश्रवणानन्तरं यथा भयनिवृत्तिर्भवति एवञ्च निवृत्तिं बोधयति वा न वा बोधयति एवञ्च निवृत्तिफलकत्वम् अस्य सिद्धस्य सिद्धार्थबोधकस्य वाक्यस्यापि वर्तते एव अत्र किमपि कर्म न प्रतिपादितं वर्तते कार्यबोधकत्वं नास्ति एतत् कुरु एतत् न कुरु इति नोच्यते अत्र अथापि क्रियापरत्वं नास्ति अस्य वाक्यस्य अथापि निवृत्तिरूपप्रयोजनं भवत्येव तदेव उच्यते हर्ष भय निवृत्तिरूपफलवत्वं दृष्टम् हर्षभयनिवृत्तिरूपत्वम् इति अस्माभिः न पठनीयम् हर्षाख्यप्रयोजनम् भयनिवृत्तिरूपफलवत्वं दृष्टम् इत्यर्थः किञ्च स्फुटमस्य तद्वत्वं परिदृश्यते सत्यं ज्ञानमनन्दं ब्रह्म यो वेद निहितं गुहायां सोष्टुते सर्वान् कामान् सह ब्रह्मणा इत्यादिषु एवञ्च तत्रापि स्फुटम् अस्य तद्वत्वं परिदृश्यते प्रयोजनवत्वं परिदृश्यते सत्यं ज्ञानमनन्दं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोष्णुते सर्वान् कामान् सह ब्रह्मणा विपच्यत इति तैत्तरीयवाक्यं श्रूयते तत्रैव उत्तरत्र लिखितं सोष्णुते सर्वान् कामान् सह ब्रह्मणा इति वर्तते ब्रह्मणा सह यदा ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म इति सिद्धवस्तुनः ब्रह्मणः ज्ञानं भवति ब्रह्मस्वरूपं ज्ञायते अनेन ज्ञानेन च सः ब्रह्मज्ञानप्राप्त्यनन्तरं सः सर्वान् कामान् समश्नुते इति प्रयोजनमपि लिखितं वर्तते एवञ्च प्रयोजनवत्वं सिद्धम् अतः न च उक्तरीत्या क्रियापरता तस्य शक्या वक्तुं क्रियापरत्वम् अत्रापि वर्तते पुत्रस्ते जातः धनं ते दास्यामि अथवा पुत्रस्ते दासः इत्यस्मिन् वाक्ये अथवा नायं सर्पः इयं रज्जुरेव इत्यादि वाक्येष्वपि क्रियापरत्वं कथमपि बोधयितुं परम्परया शक्यते इति यद्युच्यते तर्हि तथा नास्ति तस्य क्रियापरत्वकथनं दुःशकम् यतः प्रकरणभेदात् प्रत्युत कर्मतत्फल विगानात् श्रुतहानि अश्रुतकल्पना प्रसंगात् एतदुच्यते अतः प्रकरणभेदः अत्र वर्तते अस्मिन् प्रकरणे इदानीं किं केवलं फलमुच्यते तत्र कार्यपरत्वं नोच्यते एवञ्च अस्मिन् प्रकरणे तथैव उच्यते अतः विधिवाक्यत्वम् अत्र नास्ति प्रत्युत कर्म तत्फल विगानात् श्रुतहानि अश्रुतकल्पना प्रसंगात् यदि तथा भवद्भिरङ्गीक्रियते श्रुतस्य हानिर्भवति अश्रुतस्य क्रियापरतायाः स्वीकृतिर्भवेत् इति कृतहानि श्रुतहानि अश्रुतकल्पना प्रसंगः भवति इदानीं टीकायां तस्य विवरणं क्रियते यथा हरे नमः 20% वर्तते अतः फलवत्वं दृष्टं पुत्रस्ते जातः इत्यादि किञ्च तस्य तद्वाक्यगणस्य तद्वत्वं फलवत्वं स्फुटं परिदृश्यते एवं सत्यं ज्ञानमनन्तं मुख्यम् आदिपदात् अन्यद्वाक्यस्य परिग्रहः भवति रसो वैसः रथज्ञह्येवायं लब्ध्वानन्दी भवति इति उपनिषदि एतद्वाक्यमपि उच्यते एवञ्च ब्रह्मणा सह सर्वकाम अशनं ब्रह्मज्ञान आनन्दित्वं विस्फुटं प्रतीयते इत्यर्थः एवञ्च ब्रह्मणा सह सर्वकाम अशनं ब्रह्मज्ञानानन्दित्वं ब्रह्मज्ञान
आनन्दित्वं स्पष्टतया प्रतिभासते एवञ्च प्रयोजनं तत्रैव लिखितं वर्तते श्रुतौ एव लिखितं वर्तते अतः प्रयोजनशून्यत्वं न वक्तव्यं सिद्धवाक्यस्यापि इत्यर्थः प्रकृतां संगतिं भङ्क्तुमुक्ते न चोक्त इति तस्य तद्वाक्यगणस्य प्रकरणभेदादिति अन्यत् कर्म तदेव उच्यते एतत् कर्म प्रकरणं न भवति अतः अत्र अस्यापि विधिवाक्यत्वकल्पनं दुश्शकम् इत्यर्थः अन्यत्तु ज्ञानप्रकरणं तदेव उच्यते अन्यत् एतद् कर्मप्रकरणम् अन्यद्वर्तते तद् ज्ञानप्रकरणम् अतः ज्ञानप्रकरणे एतद्वर्तते कर्मप्रकरणं नास्ति अतः अत्रापि तद्वक्तुं न शक्यते प्रकरणैकवाक्ये तु तथात्वं सम्भवेत् यदि प्रकरणं समानं भवति यदि इदमपि कर्मप्रकरणमेव भवेत् तर्हि बलात् अत्रापि कर्मपरत्वं वक्तुं शक्यते परन्तु तथा नास्ति प्रत्युत इति वेदान्ते कर्म तत्फलञ्च विनिन्द्यते तत् यथा इह कर्मचितो इत्यादि वाक्याच्च इति वेदान्ते कर्म तत्फलञ्च विनिन्दते अस्य अर्थः कः वेदान्तेषु तत्र गीतायामपि यदुच्यते गीतायामपि स्वर्गादिफलं यद् उपलभ्यते कर्मणः सकाशात् स्वर्गादिफलं त्रैगुण्यविषया वेद निस्त्रैगुण्यो भवार्जुन इत्यादि स्थले एतदुच्यते किमुच्यते तत्र कर्मणां ज्योतिष्टोमादिकर्मणां स्वर्गादिफलम् उपलभ्यते इत्युच्यते परन्तु वेदान्ते तत्कर्म विनिन्द्यते तत्फलञ्च विनिन्द्यते यतः तत्कर्मणः सकाशात् अस्माकं यत् फलम् उपलभ्यते तत्फलं पुनः नित्यं फलं न तदनित्यं फलं तदेव उच्यते तद्यथा इह कर्मचिताः लोकाः क्षीयन्ते तथैव पुण्यचिताः लोकाः अपि क्षीयन्ते इति पूर्वमेव एतद्वाक्यम् अस्माभिः पठितम् कर्मणा सम्पादितलोकाः स्वर्गादिलोकाः यथा क्षयं गच्छन्ति अथवा लोके यथा क्षयं गच्छन्ति तथा पुण्येन अर्जिताः स्वर्गादिलोकाः अपि पुनः क्षीणतां गच्छन्ति इत्यर्थः तदेव उच्यते अतः तद्विनिन्द्यते तत् यथा इह कर्मचितो ब्राह्मणो कर्मचिताः लोकाः इत्यादि वाक्यं तत्र तद्वैक्यवाक्यता दूरोत्सारिता एवञ्च तद्वाक्यैकवाक्यत्वम् अत्रापि वक्तुं शक्यते यदि कर्मप्रकरणं भवति तर्हि अत्रापि विधिवाक्यत्वं वर्तते विधिवाक्येन सह सिद्धार्थबोधकवाक्यस्य च एकार्थबोधनेन एकतात्पर्यवत्वम् उक्त्वा वेदैक तद्वाक्यैकवाक्यत्वं वक्तुं शक्यते इति मीमांसायां यथा कल्प्यते तथा अत्रापि कल्पनं दुश्शकम् तद्दूरोत्सारिता इति उच्यते नैव अस्माभिः तथा अत्रापि एवं कल्पयितुं शक्यते कल्पयामः इति यदि आग्रहः क्रियते तर्हि श्रुतहानिः अश्रुतकल्पना प्रसङ्गात् इत्युच्यते तदेव उच्यते श्रुतं ब्रह्मपरत्वं हीयते सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यानां किं परत्वं ब्रह्म अस्तित्वपरत्वं वर्तते अस्य वाक्यस्य किं कर्मपरत्वं यदि स्वीक्रियते तर्हि श्रुतस्य सिद्धब्रह्मपरत्वं यद्वर्तते तस्य त्यागः भवति अश्रुतं किं भवति कर्मपरत्वं यद्यपि अस्मिन् वाक्ये कर्मपरत्वं न बोध्यते तथापि अश्रुतस्य कर्मपरत्वस्य यद्यङ्गीकारः क्रियते तर्हि श्रुतहानिः अश्रुतकल्पनं भवति कर्मपरत्वं कल्पेत तथा च शब्दस्वारस्य भङ्गादयः दोषाः प्रसज्येरन् अतः शब्दस्य स्वरसतः यः अर्थः प्रतिभाति
तादृश अर्थस्य परित्यागः भवेत् अश्रुतस्य अर्थस्य कल्पनं भवेत् इति श्रुतहानिः अश्रुतप्रसङ्गः इत्यस्य अयमपि कश्चन अर्थो भवति स्वरसतया यः अर्थः वक्तुं शक्यते तस्य हानिर्भवति तदेव उच्यते शब्दस्वारस्य भङ्गादयः दोषाः प्रसज्येरन् अतः अत्रापि वाक्यैकवाक्यत्वम् अङ्गीकृत्य यथा मीमांसाशास्त्रे वायुर्वै क्षेपिष्टा देवताः वायव्यं श्वेतम् आलभेतभूतिकामः वायुर्वै क्षेपिष्टा देवताः देवता इति यद्वाक्यं वर्तते तत्र यथा वाक्यैकवाक्यत्वम् उक्त्वा अर्थवादवाक्यानामपि एकवाक्यत्वं विधिवाक्येन एकवाक्यत्वम् एकतात्पर्यवत्वम् उक्त्वा कर्मपरत्वं यथा बोधयितुं शक्यते तद्वदत्र वाक्यैकवाक्यत्वम् एकतात्पर्यवत्वम् अर्थात् कर्मपरत्वं सिद्धवाक्यानामपि बोधयित्वा तथा कर्तुं शक्यते इति न वक्तव्यम् श्रुतहानिः अश्रुतकल्पना प्रसङ्गात् इत्युच्यते अतः हरये नमः उत्तरत्र